यदि तत्र कृत्स्नस्य वेदस्य विचारः तदेव कृष्णस्य स्वाध्यायस्य अध्ययनं पूर्ववृत्तम् पूर्ववृत्तम् अपेक्षत इति तदानन्तरीयवचनम् उपपद्यते। स्पष्टं भवति न वा? जी शांति। अतः शब्देन कृष्णस्य स्वाध्यायस्य विवक्षितत्वात् तं कृष्णं वेदमध्यापयीत एवं वाक्यं वर्तते, स्वाध्याये वाक्यं। जी सुन। गर्भादष्टमे वर्षे माणवकम् उपनयित तं कृष्णं वेदमध्यापयति। कृष्णं नाम भवति साङ्गवेदः और अस्य साङ्गवेदः, तदनन्तरं तस्य कृष्णं नाम त्रिकाण्डाशेषं वेदम् अध्यापयति। जी अतः अतः शब्देन कृष्णस्य स्वाध्यायस्य विवक्षितार्थत्वं तत्र हेतुना उच्यते। कृत्स्नस्य तो कश्चित् अंशविशेषः, यथा भामतीकारमध्ये श्रुति इति पदम् उपनिषत्स्वेव रूढी, इहापि वक्ष्यति यत् श्रुति इति पदम् इहापि वक्ष्यति अग्रे यत् श्रुतिः परमतात्पर्यनिश्चायकत्वात् श्रुति शिरसाम् एव तावत् प्रामुख्यम्, उपनिषद्भागस्य एव प्रामुख्यम्। किन्तु अत्र यदि तत्र कृष्णस्य वेदस्य विचारः तदेव कृष्णस्य स्वाध्यायस्य अध्ययनं पूर्ववृत्तम् अपेक्षत इति तदानन्तरीयवचनम् उपपद्यते। आनन्तर्यशब्दः यत्र अधशब्दः अथातो धर्म जिज्ञासा, अतः इति पदे आनन्तर्यम् अथ इति शब्दस्य यदा आनन्तर्यम् अर्थः क्रियते तो तत्र आनन्तर्यवचनम् उपपद्यते कृष्णस्य स्वाध्यायस्य विवक्षितार्थत्वात्। विवक्षितार्थाय तस्मिन् साध्ये हेतुत्वं तदेव उपपद्यते। कृष्णस्य कृष्णत्वम् अतो यथा गृहीतानि आज्यानि भवन्ति न हि यत्र अनुयाजा युज्यन्ते। यथा अस्मिन् वाक्ये रहितानि आज्यानि भवन्ति न हि अत्र अनुयाजा युज्यन्ते इति आतिथ्यप्रकरणगतेन वाक्येन आतिथ्यायामेव औपभृतदृष्टान्तगृहीतविवच्छेदेन क्रियमाणेषु अनुयाजः आतिथ्यांगत्वेन भवति। आतिथ्यांगत्वेन अनुयाजस्य अभावरूपहेतुसाधारणात् अन्यत्रापि यत्र इष्ट्यन्तरे अनुयाज्यानाम् अभावः प्रमितः तत्र सर्वत्रापि च सिद्ध्यति। यथा वा क्षितिमात्रं निर्दिश्य सकर्तृकत्वे साध्यमानेऽपि कार्यत्वहेतुसाधारण्यात् अन्यत्रापि यत्राङ्कुरादौ कार्यत्वम् अनुसंहितम् अस्ति तत्र सर्वत्रापि तत् सिद्ध्यति। चतुर्गृहीतानि याज्यानि भवन्ति तत्र अनुयाजाः न युज्यन्ते। अनुयाजानाम् आतिथ्यङ्गत्वेनैव स्वीकार्यात् अनुयाजानाम् अत्र ग्रहणं न भवति। एनं यानम् अनुसृत्य यथा वा अत्र अपरा युक्तिः उदाहरणं दीयते। यथा वा क्षितिमात्रं निर्दिश्य सकर्तृकत्वे साध्यमानेऽपि कार्यत्वहेतुसाधारण्यात् अन्यत्रापि यत्राङ्कुरौ कार्यत्वम् अनुसंहितम् अस्ति तत्र सर्वत्रापि तत् सिद्ध्यति। क्षितिमात्रं निर्दिश्य सकर्तृकत्वे साध्यमानेऽपि कार्यहेतुत्वसाधारण्यात् अन्यत्रापि यत्र अंकुरौ कार्यत्वम् अनुसंहितम् अस्ति तत्र सर्वत्रापि तत् सिद्ध्यति। क्यों जी शिवम जी? जी समीचीनम्। अधिगतम्? समीचीनः। तत्र पौर्वापर्यं न लगति किं शास्त्रात् क्षितिमात्रं निर्दिश्य सकर्तृकत्वे साध्यमाने कार्यत्वहेतुसाधारण्यात् अन्यत्रापि यत्र कार्यत्वहेतुसाधारण्यम् अंकुरादीनामुत्पत्तिः यत्र निर्दिष्टं तथा
यथा यत्र अन्यत्रापि तद् व्यतिरिक्तम् अपि यत्र निर्दिष्टं बीजात् अङ्कुरः क्षित्यादौ अङ्कुराणाम् उत्पत्तिः यत्र यस्मिन् देशपरिमिते निर्दिष्टं ततः अन्यत्रापि तत्र अङ्कुरादौ कार्यत्वम् अनुसङ्गितम् अस्ति। ये केवल तस्मिन्नेव देशे पृथिव्यां वक्तानि बीजानि बीजानि अङ्कुरायन्ते इति नहि, अन्यत्रापि अङ्कुरादौ कार्यत्वम् अनुसङ्गितं तत्र सर्वत्रापि सिद्ध्यति। तद्वत् दृष्टान्तः वर्तते। एकस्तु दृष्टान्तः अत्र किमासीत्, चतुर्गृहीतानि याज्यानि भवन्ति तत्र अनुयाजानाम् अग्रहण इत्यादिवत्। अत्र द्वितीये परिच्छेदे द्वितीये उदाहरणे क्षितिमात्रं निर्दिश्य सकर्तृकत्वे साध्यमानेऽपि कार्यत्वहेतुसाधारण्यात् अन्यत्रापि तत्र यत्राङ्कुरो कार्यत्वम् अनुसङ्गितं तत्र सर्वत्रापि तत्सिद्ध्यति। तथा अत्र धर्मजिज्ञासा इति विशिष्य प्रतिज्ञानेऽपि हेतुसाधारणात् धर्मपरात् अन्यत्रापि वेदभागे विचारः कर्तव्यः इति सिद्ध्यते। धर्मजिज्ञासा अथातो धर्मजिज्ञासा इत्यत्र विशिष्य प्रतिज्ञाने हेतुसाधारण साधारण्यात् धर्मपरात् अन्यत्रापि वेदभागे विचारः कर्तव्यः। अत्र अनेन मन्ये अग्रे आशङ्क्यमाण अनर्थक्यमतथानाम् इति आक्षेपत्रीणां परितोषाय किमपि उपक्रमः वर्तते। शोभनम् जी स्वामीचरण। किञ्चित् धर्मशब्दः धर्म ब्रह्म साधारण्य, किन्तु धर्मशब्दः धर्म ब्रह्म साधारण्येन अलौकिक श्रेयस्साधनवाची। ये प्रथमः चतुर्विधानि चतुर्ग्रही भवन्ति। द्वितीये उदाहरणे अंकुरादौ कार्यत्वं। हाँ जी। क्षितिमात्रं निर्दिश्य सकर्तृकत्वे साध्यमानेऽपि कार्यत्व हेतु साधारण्यात् अन्यत्रापि यत्र अंकुरादौ कार्यत्वम् अनुसन्निहितम् अस्ति तत्र सर्वत्रापि तत्सिद्ध्यति। तस्य वेदार्थमात्रपरत्वेऽपि तत्र वेदार्थमात्रोपलक्षणं धर्मपदं धातो धर्मजिज्ञासा इति सूत्रे जिज्ञासौचित्यात् अत्र धर्मपदं वेदार्थमात्रोपलक्षणं पर्यवस्यति। जी। तत्र तस्य वेदार्थमात्रपरत्वेऽपि स्याच्चैकस्य ब्रह्मशब्दवत् इति न्यायेन चोदनालक्षणोऽर्थो धर्म इति द्वितीयसूत्रगतधर्मस्य अलौकिकश्रेयस्साधनकार्यपरत्वोपपत्तेः चोदनाशब्दस्य लिङ्गादियुक्त तदरहितवाक्यसाधारण्येन प्राप्तिबाधरहितार्थ अर्थकम् अर्थकवेदमात्रपरत्वेऽपि द्वितीयसूत्रगतस्यापि धर्मशब्दस्य अलौकिकश्रेयस्साधनमात्रपरत्वस्य वा परत्वस्य वेदार्थमात्रपरत्वस्य वा उपपत्तिश्च। तो एतावता ये मीमांस्यते यत् धर्म अथातः ब्रह्मजिज्ञासा इति स्वातन्त्र्येण ब्रह्मजिज्ञासा अनावश्यकं, धर्मजिज्ञासा इत्यस्मिन्नेव सर्वविधा जिज्ञासा समाविष्टा, कर्मजिज्ञासा एव करणीया इति पूर्वपक्षः इति वादिनाम् आक्षेपः एतावता प्रतिपादितः। पूर्वमीमांसकानाम् आक्षेपः अस्ति वा स्वामीचरण? आक्षेप पूर्वमीमांसका एकदेशिनः। जी स्वामीचरण। येषां मते ब्रह्मजिज्ञासायाः आरम्भ एव नावश्यकम्। जी स्वामीचरण। तस्मात् निर्विषयमिदं शास्त्रं नारम्भणीयम्। सम्बन्ध अविधेयाभावात् विषयाभावात् शास्त्रारम्भः न उपपन्नम् इत्याशङ्कां निराकुर्वन्नेव प्रथमसूत्रव्यावर्तनीय प्रयोजनाद्यभाव प्रयुक्त नानाशास्त्रारम्भ शङ्कोत्थापनाय भूमिकाम् आरचयति। इह इति तत्र इह औपनिषदी मीमांसा समार्थ्यते। श्रीकण्ठभाष्यमेतत् औपनिषदी मीमांसा आरभ्यते। औपनिषदि मीमांसा उपनिषद मीमांसा आरभ्यते।
तत्र औपनिषद्मीमांसा इत्यनेन तत्र धर्ममीमांसायां समर्पकानां समर्पकस्य वेदभागस्य अपि केषाञ्चित् मते विदासः जायते। सत्यम। तस्मात् निर्विषयमिदं शास्त्रं नारम्भणीयम् इति आशंकां निराकुर्वन् एव प्रथमसूत्रव्यावर्तनीय प्रयोजनादि अभाव प्रयुक्त शास्त्र अनारंभ शंकोत्थापनाय भूमिकां मारचयति इह इति इह सूत्र संदर्भ रूपे शास्त्रे अस्मिन् सूत्र संदर्भ रूपे शास्त्रे उत्तरमीमांसा अपरपर्याय ब्रह्ममीमांसा भागे वेदान्ताः ते हि साक्षात् परे औपनिषदी अत्र औपनिषद इति पदस्य व्युत्पत्तिः अवलोक्यताम्। औपनिषदि उपसमीपे ब्रह्मणः निषीदन्ति वर्तन्त इति उपनिषदो वेदान्ताः। जी। अत्र औपनिषत् इत्यस्मिन् क्विपन्तं न स्वीकृतम्। उप ब्रह्मणः समीपे निषीदन्ति वर्तन्त सन्निकर्षे अर्थे उपनिषत् इति पदस्य अर्थः कृतम्। जी। ते हि साक्षात् परे ब्रह्मणि तात्पर्येण वर्तन्ते न तु कर्म भागवत तदाराधन रूप यज्ञादि विधान द्वारा तत्संबंधिनी उपनिषदां परब्रह्मणि तात्पर्येण वर्तन्ते। परब्रह्मणि सन्निकर्षः तात्पर्येण भवति न तु कर्म भागवत तदाराधन रूप यज्ञादि विधान द्वारा तत्संबंधिनी। जी। सन्निकर्षः अत्र तात्पर्य दिशा सन्निकर्षः वर्तते न तु कर्म उपासना इत्यादि आवाहयामि स्थापयामि सम्मुखी भव सन्निधो भव इत्यादि रूपः सन्निकर्षः अत्र अभिप्रेतः। जी। तद विषया मीमांसा तदर्था विधानोपयोगी न्यायग्रथनात्मिका समारभ्यते। ब्रह्म विषया मीमांसा तदर्थन अर्थ अभिधान योगिनी योगी न्याय प्रथनात्मिका ग्रथनात्मिका समारभ्यते भगवता वादरायेण प्रस्तूयते। उपनिषदी इति सप्तम्यन्त पाठे अपि अयमेव अर्थः। अब यत् औपनिषदी मीमांसा आरभ्यते तो औपनिषदी उपनिषद मीमांसा औपनिषदी मीमांसा अत्र सप्तमी अपि वर्तते औपनिषदी इत्यस्मिन्। जी। जी समीचीनम्। उपनिषत् औपनिषत् इस्मिन् अस्मिन् तु उपनिषदे भवः औपनिषत् तं तु औपनिषतं पुरुषं मिच्छामि तत्र प्रसिद्ध प्रयोगः श्रुति तत्र प्रयोगः वर्तते आर्षप्रयोगः। तो औपनिषत् संबंधी औपनिषदी व्याख्यामारभ्यते किन्तु अत्र सप्तमी पक्षे भी अयमेव अयमेव अर्थः। समीचीनः। तत्र उपरि उपरि यदस्ति नान् यज्ञादिविधानद्वारा तत्सम्बन्धिनी तत्सम्बन्धिनी इत्यस्य समीचीनः। द्विप्रकारः भवति। अत्र औपनिषद उपसमीपे परब्रह्मणो निषीदन्ति वर्तन्त इति उपनिषदो वेदान्तः। योनम् जी समीचीनम्। उपनिषदाः साक्षात् परब्रह्मणि तात्पर्येण वर्तन्ते। उप इत्यनेन देशनिर्देशः नास्ति। एवम् एवमेव। उभयसन्निकर्षः भवति गुरुः शिष्यस्य सन्निकृष्टः सन् किमपि गुरोः अध्यापितम् अधिगच्छति तद्वत् उपनिषत् तत्र देशनिर्देशः नास्ति किन्तु तात्पर्यनिर्देशः। जी समीचीनः। तात्पर्यनिर्देशे सति भगवत्तदा साक्षात् परब्रह्मणि कथं वर्तन्ते तात्पर्येण इत्येव अस्य सामीप्यम् इति अर्थः। तात्पर्येण सामीप्यम्। जी जी। तत्व कर्मभागवत तदाराधन यज्ञ विधान इत्यादि तत्र तु भगवता आवाहन स्थापन और किं भवति सम्मुखीकरणम् अवगुण्ठनम्। तत्र वस्तः सर्वव्यापकस्य भगवतः
किं भवति सामीप्यं जी तात्पर्येण तत्र नास्ति। जी जी भाष्ये शाङ्करभाष्ये भगवता प्रोक्तं भाष्यकारेण यः सर्वव्यापकः विष्णुः शालग्रां शिलायां स्थितः न प्रसीदति नितरां प्रसीदति। ये सर्वव्यापकः भगवान् सर्वव्यापकः सन्नपि तस्य सर्वव्यापकत्वे सर्वत्र तु तस्य अर्चना इत्यादिकं भवितुं विधातुं न शक्यते। अत एव शालग्रामशिलायाम् अर्थः प्रसीदति। जी जी शालग्रामशिलायां यथा सामीप्यं भाव्यते तद्वद् अत्र नाभिप्रेतम्। अत्र तात्पर्येण सामप्यं तात्पर्येण सामीप्यं। तात्पर्येण सामीप्यं भवति। जी जी ये वही पंक्तियाँ। जी सर। तो इह कर्म ब्रह्म परभागद्वय समुदायात्मके वेदे य उपनिषदभागः तत्र मीमांसा तदर्थ निर्णयोपयोगी न्याय प्रथन सूत्र संदर्भात्मिका समारभ्य समारभ्यत समारभ्यत औपनिषदी मीमांसा। अत्र औपनिषदी मीमांसा इत्यस्य अत्र अध्याहारः भविष्यति। समारभ्यत समारभ्यत इति संदर्भ सूत्र संदर्भ सात ते औपनिषदि उपसमचर्यो जातम्। उपनिषदि इति सप्तम्यन्त पाठिवे अयमेव अर्थः अर्थतः कश्चित् विभ्रम भेदः न भवति। पूजित विचारवाची मीमांसा नाम पूजित विचारः मीमांसा तदर्थ निर्णयोपयोगी न्यायप्रथन पर सूत्र संदर्भात्मिका समारभ्यत इत्यर्थः। पूजित विचारवाची मीमांसा शब्दो अत्र उपयोगिनी तदुपयोगी न्याय ग्रथने तदर्थ सूत्र संदर्भ रूपे शास्त्रे वा लक्षणया वर्तते। अत्र मीमांसा शब्दः मीमांसायाम् उपयोगी न्यायस्य ग्रथने तदर्थ सूत्र संदर्भ रूपे शास्त्रे वैकल्पिकेन वैकल्पिकोऽयम् अर्थः। लक्षणया यो अर्थः तु वैकल्पिकः मुख्यस्तु अर्थः कर्म कर्म ब्रह्म भागद्वय समुदायात्मके वेदे य उपनिषदभागः तत्र मीमांसा तस्य निर्णय उपयोगिनी प्रथम रूप संदर्भात्मिका आरभ्यते। जी सर। केचित् उपनिपूर्वकं शदरिगत्यवसा अवसादते अस्मदादय जी उपनिपूर्वकं नितरां शातयति निशातयति रोगादि संसार रोगादि दुःखान् इति उपनिषत् उपनिपूर्वकं कुपत् क्विप् अन्तस्य एवं एवं अर्थस्य स्मरणात् इति भगवान् भाष्यकार। हम्म, जी सांचरा। क्विपन्त पक्षे केचित् उपनिपूर्वकं शदलिरि विशरण गत्यवसादने सु इति धातोरवसादनार्थ विषयात् क्विपि निष्पन्न उपनिषत् शब्दः संसार मूलस्य नितराम् अवसादनीय तत्र संसारादि रोग दुख इत्यादीनां नितराम् अवसादनीषु ब्रह्मविद्यास्वेव प्रसिद्ध इति सोऽपि तत्साधनेषु वेदान्तेषु लक्षणया वर्तत इति वदन्ति। तदाहु प्रवृत्ति हेतु निःशेषांस्तन्मूलोच्छेदकत्वतः यतो अवसादयेद् विद्या तस्मादुपनिषत् उपनिषद भवेत्। यथोक्त विद्या बोधित्वाद अन्यथोपि तद अभेदतः भवेद उपनिषन्नामा लांगलम नाङ्गलं जीवनं यथा इति अस्मिन् पक्षे जी सांच। मोक्ष साधन विद्यावाचकस्य उपनिषत् शब्दस्य तत्साधनेषु वेदान्तेषु इव तद्विषये ब्रह्मणि लक्षणोपपत्तेः श्रुतोपनिषत् गत्याभिधानात् च इति सूत्रगत उपनिषत् पदस्य भाष्ये ब्रह्मपरतया व्याख्यानमानत्वात् उपनिषदम्ब्रोः भूहि तिक्त्वम् एतामेव ब्रह्मोपनिषदं वेद इत्यादि श्रुतिपथेषु एवं वेद्ये च अर्थ एव उपनिषद प्रयोग दर्शनात् च उपनिषदी इत्यस्य ब्रह्मणि इति वा अर्थो ग्राह्यः विचारशास्त्रस्य हि अव्यवधानेन
वेदांत व्यवधानेन ब्रह्मापि विषय इति भाष्यकारः प्रथमसूत्र व्याख्यान समये क्वचिद् उपनिषत् शास्त्रं विचारणीयम् इत्यत्र ब्रह्मापि निर्दिशय निःश्रेयसकरं विचारणीयम् इति उभयथापि सूत्रतात्पर्यं वक्ष्यति। अर्थात् एकान्ततः यत् उपनिपूर्वकं क्विबन्तस्य उपनिषत् अस्य धातुः एवम् अर्थः एकान्ततः न निरसति श्रीकण्ठाचार्यः न च अप्पय्य दीक्षितारः न निरसतः श्रवणम्। जी स्वामित्र। एवं च कर्मब्रह्मरूपवेदान्तसमुदाये ब्रह्मणि मीमांसा समारभ्यत इति वाक्यस्य अर्थः। कस्य वाक्यस्य? औपनिषदि मीमांसा समारभ्यते इति वाक्यस्य अर्थः। अत्रयम् आशयः धर्ममीमांसा शास्त्रे कार्य पर वेद विभाग विचार एव वृत्तः न ब्रह्म पर वेदांत भाग विचारः। न हि अस्मिन् शास्त्रे जन्मादि सूत्रमारभ्य प्रवर्तयिष्यमाणं वेदांत भाग विचारं तत्र क्वचिदाहत्य कृतम् उपलभामहे। न च न्याय साम्य तत्सिद्धिः तत्र वर्णितेभ्यः कार्य परवाक्यार्थ निर्णायक न्यायेभ्यः अत्र वर्णयिष्यमाणानां सिद्ध ब्रह्मवाक्यार्थ निर्णायक न्यायानां भिन्नत्वात्। ननु पक्षः न हि अन्यस्मिन् शास्त्रे धर्ममीमांसा शास्त्रे कार्यपरवेद भागविचार एव वृत्तः न ब्रह्म परवेदांत वे सिद्धान्तः। जी जी ये पुरा धर्ममीमांसायां में ब्रह्ममीमांसा अपि अन्तर्भूतः। किमर्थं ब्रह्ममीमांसाया पृथक् कारम्भणीयत्वं कथम् इति बालिना आशङ्क्यते। श्रवणम्। न हि अन्यस्मिन् शास्त्रे अत्र अन्यस्मिन् शास्त्रे धर्ममीमांसा शास्त्रे कार्यपरभेदविभाग विचारे एव वृत्तः एव इति तत्र कार्यपरभेदविभाग एव न वृत्तः न ब्रह्मपर वेदान्तभाग विचारः। न हि अन्यस्मिन् शास्त्रे जन्मादिसूत्रम् अन्यस्मिन् शास्त्रे मीमांसा ये उत्तरमीमांसायां जन्मादिसूत्रम् आरभ्य प्रवर्तयिष्यमाणं वेदान्तविभागविचारं तत्र क्वचित् अत्युत्कृतम् उपलभामहे। तत्र पूर्वमीमांसा इदानीं न्यायात् स्पष्टं न आयाति। जी अत्र वादिना आशङ्क्यते पुरा आशङ्कितम् आसीत् यत् धर्मशास्त्रे एव ब्रह्मशास्त्रस्य ब्रह्मज्ञानं समाविष्टम्। पृथक् ब्रह्मजिज्ञासा तु ब्रह्मजिज्ञासा इति उत्तरमीमांसायाः ग्रन्थारम्भः व्यर्थः। सत्यं जी तस्य अत्र प्रत्युत्तरं दीयते। धर्ममीमांसा शास्त्रे वेदभागविचार एव वृत्तः। जी धर्ममीमांसायां कार्यपर वेदविभाग विचार एव वृत्तः। तत्र धर्ममीमांसा सूत्रे अथातो अतः इति शब्दस्य कृष्णवेदम् अध्यापयित। कृत्स्नं काक्ष्णी अर्थे अतः इति लिखितम्। धर्मादिसूत्रम् आरभ्य प्रवर्तयिष्यमाणं वेदान्तभागविचारं तत्र मीमांसा पूर्वमीमांसा शास्त्रे क्वचिदिहात्य कृतं न उपलभामहे। तो न्याय सामान्यात् तत्सिद्धि स्यात्। तत्र ये प्रयोजन न्याय इत्यादि सामान्येन तो तत्र अस्यैव जन्माद्यस्य इत्यस्यैव तत्रापि संगतिः न्याय सामान्येन कथं सिद्धिः न शक्यते। तत्र वर्णितेभ्यः कार्यपरवाक्यार्थ निर्णायक न्यायेभ्यः अत्र वर्णयिष्यमाणानां सिद्ध ब्रह्मवाक्यार्थ निर्णायक न्यायानां भिन्नत्वात्। अत्र सिद्ध भूतं हि ब्रह्म पुरुष व्यापार तंत्राभावः भूते ब्रह्म सत्यं अप्यो धर्मः पुरुष व्यापार तंत्रापेक्षा इति अस्माकं भगवता भाष्यकारेण अस्यापनेन अत्र केवलं किञ्चित् भव्यः भूत इति स्थाने सिद्ध इति पदं प्रयुक्तम्। तत्र वर्णितेभ्यः कार्यपरवाक्यार्थनिर्णयान्यायेभ्यो
अत्र वर्णयिष्यमाणानां सिद्धब्रह्म प्रवाक्यार्थ निर्णायक न्यायानां भिन्नत्वात्। समीचीन। भव्य भव्य एव भव्य शब्दस्य एव भावी पर्यायस्य। भावी धर्मः क्रियमाणः यज्ञानि धर्मः अपूर्वाजीजनकत्वेन फलतया परिणमिष्यति। जी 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 सर। एवं ब्रह्म भूतवस्तुः तस्य किमपि युतुपात्य आप्यपाय संस्कार पाक्य आप्य प्राप्य पाक्य संस्कार्यत्वं न भवन्ति ब्रह्मणः। अतएव उभयोः अत्र प्रोक्तं न च न्यायसामान्या तत्सिद्धि वर्णयिष्यमाणानां सिद्धब्रह्मवाक्यार्थ निर्णायकन्यायानां भिन्नत्वात्। भिन्नत्वात्। जी समझा। नित्यसिद्धब्रह्मणः वाक्यार्थनिर्णायकन्यायानां कार्यपरकनिर्णायकवाक्येभ्यः भेदः वर्तते न वा? वर्तते समीचीनम्। वर्तते। अत्र शंका भवति ननु कृष्णवेदार्थविवक्षा रूप साधारण्यात् वेदांतार्थ निर्णयोपयोगिनी योगी न्यायग्रथनम् अपि तत्र कृतमेव यथा कथञ्चित् उत्पादनीयम् इति चेत् न। न। हम्म, कृष्णम् इत्यनेन वेदस्य उभयोः कर्ममीमांसा ब्रह्ममीमांसा इति उभयोरपि ग्रहणं शक्यः। किन्तु जी तन्न समझा। भवति। तन्न भवति। कृष्णवेदार्थ विवक्षा रूप हेतु साधारण्यात् वेदांतार्थ निर्णयोपयोगिनी योगी न्यायग्रथनम् अपि तत्र पूर्वमीमांसायां कृतमेव। तो यथा कथञ्चित् उपपादनीयम् अग्रे इति चेत् न। तत् निराक्रियते। इति चेत् न वेदाध्ययनानन्तरं तदध्ययनादेव कारकहेतुर्वेदस्य विवक्षितार्थत्वात् ज्ञापकहेतुर्वा सर्वैरप्यधीतवेदैः धर्मविचारः कर्तव्य इति धर्मजिज्ञासा सूत्रेण प्रतिज्ञायते। ज्ञायते। जी समझा। उभयोः अ, तत्र कः भेदः? वेदाध्ययनानन्तर्यं तदध्ययनात् एव कारकहेतोः स्वाध्यायानन्तर्यं तु सामान्य। जी समीचीन। यस् अस्माकं भाषा भगवन् यदि अन्तरालेखेन किमपि जिज्ञासितव्यं तर्हि एवं करणीयम्। जी हस्तोत्तोलन। हा जी हस्तोत्तोलनं। जी समझा। चलो अग्रे पठ्यवान्। जी समीचीनः। वेदाध्ययनानन्तरं तदध्ययनादेव कारकहेतुर्वेदस्य विवक्षितार्थत्वात् ज्ञापकहेतुर्वा सर्वैरपि अधीतवेदैः धर्मविचारः कर्तव्य इति हि धर्मजिज्ञासासूत्रेण प्रतिज्ञायते। न न तु प्रणेत्रैव सकलवेदार्थविचारोपयोगिन्या न्यायग्रथनं कर्तव्यम् इत्यपि। ततश्च यत्र कृत्स्नं वेदम् अधीत अथातो धर्मजिज्ञासा सर्वैरपि अधीतवेदैः धर्मविचारः कर्तव्यः। अत्र सर्वैरप्यधीतवेदैः इत्यस्य कश्चित् पाठभेदः वर्तते। जी अत्र टिप्पण्यां अनुसरणः स्पष्टं न कृतम्। वेदैर्विचारः करणीयः उभयभागे उभयोः। धर्मजिज्ञासायाः पूर्वं पश्चाश्च ब्रह्मजिज्ञासा कर्तव्यम्। अस्य मते यः उभयत्र येन धर्मजिज्ञासा विहिता उभयत्र यः अधीतवेदः वेदस्य कर्मकांड उपासनाकांड और उपनिषद भागम अधीत्य तदनन्तरं कर्ममीमांसा धर्ममीमांसा वा करणीयम् उभयत्र। जी समीचीनम्। कुतो धर्ममीमांसा सूत्रकृत इव ब्रह्मविचारोपयोगी न्यायग्रथनम् अपि कर्तव्यम् इति सिद्धि प्रत्याशा। जी
अपरः वर्तते धर्ममीमांसा सूत्रकृता कृत एव ब्रह्मविचारोपयोगी न्यायग्रथनम् अपि कर्तव्यम्। जी। तत्र एक पुरुषकर्तृकम् उभयपुरुषकर्तृकं वा इत्यस्य शास्त्रार्थः रूढः। अच्छा। अच्छा। वस्तुतस्तु जी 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 स्वामी जी। धर्मजिज्ञासा सूत्रगतस्य अतः शब्दस्य ज्ञापकहेतुपरत्वे धर्मस्य विचार्यत्वं साध्यं प्रति वेदस्य विवक्षितार्थत्वं साधकहेतुत्वेन न उपनिश्यते। यो विवक्षितार्थः सो अधीतवेद कर्तव्यार्थ विचारः कृष्णवेद अधीतवेदस्य यः विचारः कर्तव्यः इत्येवत्र विवक्षितार्थः इति सामान्य व्याप्तौ असत्शास्त्रादिषु व्यभिचारात् तत्र असत्शास्त्रेषु वेदव्यतिरिक्तेषु शास्त्रेषु व्यभिचारात् यो वेदो विवक्षितार्थः इति विशेषणे व्याप्तिग्रहस्थानाभावात्। जी स्वामी जी। किंतु सांगवेदाध्ययनवताम आपात प्रतिपन्न निर्णयार्थम अग्निहोत्रादि वाक्यार्थ विचारम चिकीर्षताम विषनिर्हरणादि मंत्रवत् तत्रापि अविवक्षितार्थत्व शंकया विचार प्रवृत्ति प्रतिबंधक प्रसक्तौ तन्निरासार्थत्वेन उच्यते। सांगवेदाध्ययनवताम आपात प्रतिपन्न धर्म निर्णयार्थम ये आपात प्रतिपन्न धर्म से निर्णयार्थम अग्निहोत्रादि वाक्यार्थ विचारम तत्र सांगवेद्येने एक ज्योतिष्टोमेन यजेत इति अग्निहोत्रादि विधाने किं तत्र सांगवेदाध्ययनं तत्र न समाविश्यते। तावद्देशमात्रं चिकीर्षतां विषनिर्हरणादि मंत्रवत् तत्रापि अविवक्षतत्वार्थ तत्र विषनिर्हरणादि मंत्राणाम् एव विषादि निवारणे प्रयोगः भवति। संपूर्णस्य अथर्वणवेदस्य तत्र यद्वा कस्य संपूर्ण गारुडीत्या तत्र न प्रयुज्यते। जी स्वामी। विचार प्रवृत्ति निबंधक प्रसक्तौ निरासार्थत्वेन उच्यते। अवशिष्टो भागः जी स्वामिजृणां मध्ये किञ्चित् अवशिष्टम् अस्ति स्वामिजृणां। किंतु सांगवेदाध्ययनवताम् आपात प्रतिपन्न धर्म निर्णयार्थ आपात एकः प्रतिपन्न द्वितीयं पदम् आपात प्रतिपन्न धर्म निर्णयार्थम अग्निहोत्रादि वाक्यार्थ विचारम चिकीर्षता। धर्ममीमांसा कृष्णं वेदम अध्यापयेत वेदाध्ययनम यावत्तु सामान्यम् किंतु सांगवेदाध्ययनवताम् आपात प्रतिपन्न धर्म निर्णयार्थम अग्निहोत्रादि वाक्यार्थ विचारम चिकीर्षता विषनिर्हरणादि मंत्रवत् तत्र विषनिर्हरणादि मंत्राणां यथा तत्र वाक्यार्थः भवति विषनिर्हरणाय उपयोगी यावत् मंत्राः विषनिर्हरणादि मंत्राणां ये तत्र संपूर्णं कृष्णवेदाध्ययनं तत्र किं करिष्यति। अहिंस सर्वांजं भयं सर्माक्ष जातु धान्यो धराचीः परासुवा तो विषनिर्हरणादि मंत्रेषु प्रथमो दैवो विषक्कहिंस सर्वांजं भयन् यदि प्रभृतिमन्त्राणाम् एव तत्र व्यापारः तत्र कृष्णवेदाध्ययनस्य अत्र किं प्रयोजनं। तो विषनिर्हरणादि मंत्रवत् तत्रापि अविवक्षार्थत्व शंकया अविवक्षत्वार्थ शंकया विचार प्रवृत्ति प्रतिबंधक प्रसक्तौ विचार प्रवृत्ति प्रतिबंधक प्रसक्तौ तन्निरासार्थत्वेन उच्यते। सामान्य व्याप्ताओ असत्शास्त्रादि व्यभिचारात् यो वेदो विवक्षितार्थो इति विशेषणे व्याप्तिग्रह स्थानाभावात्। स्पष्टं नास्ति। स्वामिचरण किञ्चित् उपरि उपरि रामचन्द्र शर्मा महाभागाः अत्र किमपि
व्याख्यास्यन्त्यस्य स्पष्टतया व्याख्यास्यन्ते। कर्मादि सन्ति क्वचित् व्यापृताः। आचार्य पुनरपि भवद्भिर्वक्तव्यं तर्हि अन्विष्यामि किञ्चित् वक्ष्यामि। यत्र व्याप्तिग्रहस्थानम् अत्र नास्ति। सामान्य व्याप्तौ असत् शास्त्रादिषु व्यभिचारात् यो वेदो विवक्षितार्थः इति विशेषणे व्याप्तिग्रहस्थानम् अत्र नास्ति। किन्तु सांगवेदाध्ययनवताम् आपात प्रतिपन्न धर्मनिर्णयार्थम् अग्निहोत्रादिवाक्यार्थ विचारं चिकीर्षताम् विषनिर्हरणादिमन्त्रवत् तत्रापि अविवक्षितार्थत्व विशेषङ्कया विचार प्रवृत्ति प्रतिबंधक प्रसक्तौ तन्निरासार्थत्वेन ये उच्यते। तर्हि सामान्यतया तत्र वेदसामान्यस्य चिन्ता प्रवर्तमाना अस्ति, अतः ब्रह्मचिन्तायाः कथार्थत्वं तत्र वक्तुं शक्यते। किन्तु मन्ये तत्र यथा क्या है असत्शास्त्राणां यत् यत् शास्त्रं तत् तत् चिन्तनीयम् इति यदि व्याप्ति गृह्यते चेत् असत्शास्त्रेषु व्यभिचारः भवति। असत्शास्त्रत्वात् तस्य चिन्ता न कर्तव्या। पुनश्च एकदेशीय चिन्तनं विषनिर्हरणादिवाक्येषु तत्र केवलं तेषामेव चिन्तनं करणीयम्, अन्येषां न करणीयम् इत्यत्र काचित् युक्तिर्नास्ति इत्येव भाति आचार्य। विचार प्रवृत्ति प्रतिबंधक प्रसक्तौ तन्निरासार्थत्वेन उच्यते। बाधक निरासार्थं च विवक्षितार्थत्वं ब्रह्मभागसाधारण्येन उपपादनीयम्, अन्यथा तद्वद् कर्म परभागो अपि विवक्षितार्थो अस्तु इति शंका स्यात्। यदि बाधक निरासार्थं विवक्षितार्थत्व प्राप्त ग्राह्य परभाग किं वर्तते पठ्यतां शिवं मुनिजी। जी, बाधक निरासार्थे च विवक्षितार्थत्वं ब्रह्मपर भाग साधारण्येन उपपादनीयम्, अन्यथा हि तद्वत् कर्मपर भागेपि अविवक्षितार्थो अस्तु इति शंका स्यात्। कृत्स्नस्वाध्यायाध्ययनान्तर्यं च वक्तव्यम्। स्वचिकीर्षित शास्त्रेपेक्षावतां प्रवृत्त्यर्थं कर्तव्यत्वेन प्रतिज्ञायमाने धर्मविचारे प्रयोजकतया कार्यपरवेदाध्ययनमात्रस्योपक्षितत्वेपि अपेक्षितत्वेपि अध्ययनविधेः कृत्स्नस्वाध्यायविषयत्वेन तदेकदेशम् उपरन्तुम् अशक्यत्वात् ये अग्रे वक्ष्यति। अधीयतां गुरूणां प्रव्रजिते मृते वा तो तावत् पुनः वेदारम्भः पुनः विधेय आसमन्तात्। अच्छा, स्वचिकीर्षित शास्त्रे प्रेक्षावतां प्रवृत्त्यर्थं कर्तव्यत्वेन प्रतिज्ञायमाने धर्म विचारे प्रयोजकतया कार्यपरवेदाध्ययनमात्रस्य अपेक्षितत्वे अपि अध्ययनविधेः कृत्स्नस्वाध्यायविषयत्वेन तदेकदेशम् अधीत्य उपरन्तुम् अशक्यत्वात्। जी, कृत्स्नम् इत्यनेन अग्रे कृत्स्नम् इत्यनेन एकस्तु साङ्गवेदम्, तं कृत्स्नं वेदमध्यापयित तत्र भवति साङ्गवेदम्। अन्यत्र कृत्स्नम् अक्षरग्रहणं पदार्थग्रहणं तात्पर्यग्रहणम् अस्मिन्नपि अर्थे केषाञ्चित् मते कृत्स्नं वेदमध्यापयित इति अर्थः क्रियते। जी, कृत्स्नस्वाध्याय एकदेशम् अधीत्य उपरन्तुम् अशक्यत्वात्। ननु महाभूत अथातः शब्दार्थ पर्यालोचनया धर्ममीमांसा शास्त्रे ब्रह्मपर वाक्य विचारो अपि वृत्त इति अवगमः। धर्म जिज्ञासा कर्तव्ये प्रतिज्ञया एव तदगमः स्यात्। अस्मिन् शब्दार्थ पर्यालोचनया एवं वरं न सिद्ध्येत यद् धर्ममीमांसा शास्त्रे ब्रह्मपर वाक्यानामपि विचारः, किन्तु धर्म जिज्ञासा कर्तव्या इति प्रतिज्ञया एव ब्रह्ममीमांसा ब्रह्मपर वाक्य विचारः अपि अस्मिन् अन्तर्भूतः इति अवगमः भवितुं शक्नोति।
जी। धर्म शब्दस्य कर्म ब्रह्मोभय साधारणत्वात् साधारणत्वात् ये पूर्व तथा ही पक्ष। जी जी समझ। तथा तथा ही ही धर्म शब्दो न यागादिजन्या पूर्ववाची किंतु यागादिकम यागादिक कर्मवाची। अपूर्वम अजानतामपि महात्म्यम उपसर्पणीयो धर्मं चरति इति यागादिकम अनुतिष्ठन्तं दृष्ट्वा व्यवहार दर्शन लोके धर्मिष्ठं प्रजा उपसर्पन्तीति इति श्रु- श्रुतौ वा तथैव तथैव लोकव्यवहारस्य अनुदर्शनाच्च यज्ञेन यज्ञमयन्त देवाः अनुवाद दर्शनात्। जी अनुवाद दर्शनात्। अनुवाद दर्शनाच्च यस्मिन् बहु वाक्यं बहु क्लिष्टं भवति एकया जी अपि जी स्वामी एकैकेन अनुवाददर्शनात् इति पाठः। लोके धर्मिष्ठं प्रजा उपसर्पन्ति इति श्रुतिः तत्र अपूर्वम् अजानतामपि यागादिकर्मवाची अपूर्वद्वारेण फलं जनयति कर्म इति येन केनचित् न ज्ञातं कि तस्य अपि महात्माय उपसर्पणीयो धर्मं चरति इति यागादिकम् अनुतिष्ठन्तं दृष्ट्वा लोके व्यवहारे स भवति सर्वेपि मीमांसां परिक्रयविधानं सर्वं न जानन्ति सर्वं मीमांसाशास्त्रम् अनधीत्य अपि एकदेशमात्रे ज्योतिष्ठोमादिवीर्येश्वर काम इत्यादि मात्रम् अवज्ञाय ज्योतिष्ठेन स्वर्गः कथं भवति अपूर्वादि जनकत्वेन इति अजानानोऽपि लोके यागादिकम् अनुतिष्ठन्तः बहवः उपलभ्यन्ते। जी स्वामी लोके धर्मिष्ठं प्रजा उपसर्पन्ति इति श्रुतौ अपि तथैव लोकव्यवहारस्य अनुवाददर्शनात्। दर्शनात् यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि पृथिव्यान्यासन् इति श्रुतौ यज्ञे धर्मशब्दप्रयोगात्। जी स्वामी अन्यत्र ये कस्य सूत्रं वर्तते यज्ञादिरेव धर्मः। यागादिरेव धर्म हाँ याग यज्ञ यागादिरेव धर्मः। यज्ञेन यज्ञमयजन्त अत्र यज्ञ इति धर्मपर्यायत्वेन सूचितं इति स्वीकृतं। श्रुतौ यज्ञे धर्मशब्दप्रयोगात् यागादिषु च न धर्मत्वजातिरेकानुगता अस्ति तस्य च प्रवृत्तिनिमित्तं स्यात् किन्तु ध्रियः प्रीतिवाचिनो धातोः ये पुनः आगता जी जी अर्तिस्तुः श्रीधरीक्षेक्षु भाया वा पदी यक्षिणीभ्यो मन जी मन प्रत्ययः सूत्रेण साधनार्थे मन प्रत्यये सति निष्पन्नो धर्मशब्दः। जी ध्रियः प्रीतिवाचे मन मन प्रत्यये सति धर्मः इति शब्दः निष्पन्नं निष्पन्नो धर्मशब्दः श्रेयस्साधनत्वं योगेन समर्पयन् भोजनादिषु प्रयोगाभावात् अलौकिक श्रेयस्साधनवाचको योगरूढ्या पर्यवसति। परिवश्य तत्र प्रीति भोजनादौ प्रीतिर्भवति सर्वेषां जी स्वामी तत्र भोजनादौ श्रेयस्साधनं योगेन समर्पयन् धर्मशब्दः भोजनादिषु प्रयोगः व्यावृत्य अलौकिक श्रेयस्साधनवाचो योगनूख्या पर्यवस्य परिवश्यति न तु तो कार्यत्वं न तो कार्यत्वं विधेयत्वं वा तत्प्रवृत्तिनिमित्ते विशेषणान्तरमपि निवेशनीयं गौरवात् गौरवात्। एवं प्रवृत्तिनिमित्तानुरोधेन धर्मशब्दस्य ब्रह्मसाधारण्ये सति धर्मजिज्ञासा कर्तव्येति प्रतिज्ञा अधीतवेदेन ब्रह्मविचारस्यापि कर्तव्यताम् अवगाह तो अवगाहत इति साधारणप्रतिज्ञासामर्थ्येन ब्रह्मविचारोपयोगी न्यायग्रथनमपि चिकीर्षितम् इति धर्ममीमांसासूत्रकृत् आशयपरिज्ञान तद्विचारोऽपि तत्र वृत्त इति अवगम्यते। न हि सर्वज्ञानां महर्षीणां ग्रन्थचिकीर्षावाचिनाम् इव मध्ये चिकीर्षा अर्वाचीनानाम् इव मध्ये विहता इति वक्तुं शक्यता इति चेत् मैवम् तत्र हेतुः ब्रह्मविचारस्यापि कर्तव्यता अधीतवेदस्य
अधीतवेदेन ब्रह्मविचारस्यापि कर्तव्यताम् अवगाहत। यथा धर्मशब्दस्य ये सत्यं वद धर्मं चर इत्यादिवत् तत्र प्रवृत्तिनिमित्त्यनुरोधेन धर्मशब्दस्य ब्रह्मसाधारण्ये सति धर्मजिज्ञासायाः कर्तव्येति प्रतिज्ञा अधीतवेदेन ब्रह्मविचारस्यापि कर्तव्यताम् अवगाहत। अच्छा जी जी स्वामी इति साधारणप्रतिज्ञा सामर्थ्येन ब्रह्मविचारोपयोगी न्यायग्रथनम् अपि चिकीर्षितम्। अधीतवेदेन यथा धर्मजिज्ञासा कर्तव्या तथैव ब्रह्मविचारस्यापि तस्य अधीतवेदस्य कर्तव्यताम् अवगाहत इति ब्रह्मविचारोपयोगी न्यायग्रथनम् अपि चिकीर्षितम्। धर्ममीमांसा सूत्रकृताशयपरिज्ञानात् तद्विचारोऽपि तत्र वृत्त इत्यवगम्यते। न हि सर्वज्ञानं तत्र धर्ममीमांसा सूत्रकृताशयपरिज्ञानात् तद्विचारोऽपि तत्र वृत्त इति अवगम्यते। धर्ममीमांसा सूत्रकारः जैमिनिः, ब्रह्ममीमांसा सूत्रकारः भगवान बादरायण बादरायणः। न हि सर्वज्ञानां महर्षीणां ग्रन्थचिकीर्षा अर्वाचीनानामिव। ये प्राचीना ये सर्वज्ञ महर्षयः ये अर्वाचीना साम्प्रतिकानामिव मध्ये विहता येषां ग्रन्थचिकीर्षा मध्ये न विहता इति वक्तुं न शक्यते। इति चेत् मैवं जी धर्मशब्दस्य अलौकिकश्चयः साधन मात्र वाचित्वे शेनयागादीनामपि धर्मत्वापत्तेः। जी वल्लभ पठामि अग्रे स्वामी आम् ये पठितं लौगाक्षि सूत्रं लौगाक्षि भास्करः स्वामी चरणापट तत्रस्य यज्ञादिरेव एवकारेण शेनयागादीनां व्यावर्तनं भवति। जी जी बलवदनिष्ठ अननुबन्धित्वं विशेषणान्तरं क्रियत इति चेत् विशेषण जी बलवद अनिष्टम अनुबंधित्वं विशेषणान्तरं अननुबंधित्वं क्रियत इति विशेषणान्तरं क्रियत इति चेत् किं तद् अनुबंधित्वं तद्विना भूतत्वं तज्जनन अयोग्यत्वं अविनाभूतत्वं तज्जननयोग्यत्वं वा यदि श्येनयागादीनामपि धर्मत्वं बलवद अनिष्ट अनुबन्धित्वं विशेषणान्तरं क्रियेत चेत् तद् अनुबन्धित्वं तद् अविनाभूतत्वं भविष्यति यद्वा तज्जननयोग्यत्वं वा भविष्यति। जी आद्येनाम् अननुबन्धित्वम् आद्ये प्रथमपक्षः किमासीत् बलवत् अनिष्ट अननुबन्धित्वम् जी अननुबन्धित्वम् अविनाभूतत्वात् अननुबन्धित्वं यद्वा जननयोग्यत्वात् अननुबन्धित्वम्। अविनाभूतः तद् धर्मत्वसामान्यात् ये शेनयागादीनामपि यागसामान्यात् धर्मत्वापत्तिः इति पूर्वपक्षः। किं तदनुबन्धित्वं तदविनाभूतं तज्जननयोग्यत्वं वा आप्ये अननुबन्धित्व तत्र अविनाभूतत्वपक्षे आद्ये शेनादीनां धर्मत्वापत्तिः तदवस्था। जी शेनादीनामपि यागसामान्यात् धर्मत्वं तज्जन्यदुरितस्य प्रायश्चित्तेन ब्रह्मज्ञानेन वा क्षपणे सत्यनिष्ठानुपपत्त्या तत्रापि भावी अनिष्टाभाव अनिष्ट अविनाभावा भावात् धर्मत्वापत्तिः तज्जन्यदुरितस्य शेनयागादिजन्यदुरितस्य प्रायश्चित्तेन नाशः भवति। ब्रह्मज्ञानेन वा ये ब्राह्मज्ञ ये प्रायश्चित्तेन नाशः यस्माकं कस्मिंश्चित् ग्रन्थे अधीतो तेन यागस्य प्रायश्चित्तं नाधितं पुंसः अस्य प्रायश्चित्तं भवति शेनयागस्य तेन यागस्य तज्जन्यप्रत्यवायादिप्रशमनार्थं ततजनमनिचाण्डाल मृतः श्वः चाभिजायते मृतश्वा चाभिजायते
जी स्वामीचरण। अभिचारकर्तुः एकजनपर्यन्तं चाण्डाल तदनन्तरं क्वारिवृत्तिः इति ग्रन्थेषु लिखितम्। अत एव तस्य शेनयागादीनां प्रायश्चित्तमपि विधीयते। तज्जन्यतुरितस्य श्रूयतां तदनुबन्धित्वा अविनाभावपक्षः अविनाभावपक्षे शेनादीनां धर्मत्वापत्तिः शेनयागस्यपि धर्मत्वं यागादिसामान्यात्। जी तो तच्चन्यदुरितस्य प्रायश्चित्तेन ब्रह्मज्ञानेन वा क्षमणे ब्रह्मज्ञानेन तस्य क्षमनं भवति। ब्रह्मज्ञानेन पुण्यपापयोः श्लेषः न भवति। तदधिगमे अश्लेषविनाशो पूर्वापरयोरघयोः। ब्रह्मज्ञानेन पाप्मनां नाशः भवति। द्वितीयः प्रायश्चित्तेन भवति। तो तज्जन्यदुरितेन ब्रह्मज्ञानेन वा क्षमणे सत्यनिष्ठानुपपत्त्या तत्रापि भावी अनिष्ट अविनाभावा भावात्। तो तत्र ब्रह्मज्ञानेन अपि तस्य कर्तृत्वं न नङ्क्ष्यति। ब्रह्मज्ञानेन यत् यत् कृतं तस्य फलं ब्रह्मज्ञानिना अपि भोक्तव्यम्। तज्जन्यहृदस्य प्रायश्चित्तेन ब्रह्मज्ञानेन वा क्षपणे सति अनिष्टानुपपत्त्या तत्रापि भावी अनिष्ट अविनाभावा भावात्। भावी अनिष्टस्य अविनाभावः तत्र सदैव वरीवर्ति न कर्मजनकतया। द्वितीये तज्जननयोग्यत्वं श्रेयसो विशेषणं तत्साधनस्य वा। तो आद्ये दोषस्तदवस्थः आद्ये कस्मिन् आद्यः पक्षः किमासीत्? बलवद अनिष्ट अनुबंधित्वम हाँ, अविनाभूतत्वम्। अभिनव एकः पक्षः अविनाभूतः, एकः पक्षः तज्जननयोग्यत्व, द्वितीयः पक्षः। जी तो आद्ये अविनाभूतपक्षे भावी अनिष्ट अविनाभावा भावात्। भावी अनिष्टस्य तत्र अविनाभावः सदैव भवति। और द्वितीये तज्जननयोग्यत्वपक्षे तज्जननयोग्यत्वं श्रेयसो विशेषणं तत्साधनस्य वा। आद्ये दोषस्तदवस्थः वैरी विपत्त्युद्देशक तदनुकूल व्यापार रूपाणां शेनादीनामेव हिंसात्वेन उत्पादन द्वारा नरकजनकतया वैरी वैरी विपत्तेः तज्जन्य प्रतीतेः श्रेयः तदजनकत्वात्। वैरी विपत्तेः तज्जन्य प्रीतेरवा श्रेयः तद अजनकत्वात्। शेनयागादिभ्यः वैरीणां विपत्तिः जन्यते। जी तो नरकजनतेन दुरितोत्पादन द्वारा नरकजनकतया वैरी विपत्तेः तज्जन्य प्रतीतेः प्रीतेर्वा। तो वैरिणः यत् नरकादिगमनं भवति तत्र विपत्तिः वैरिणः यद् भवति तेन या प्रीतिः जन्यते श्रेयः तद अजनकत्वात्। अग्रे पठ्यत। जी द्वितीये धर्म शब्द प्रवृत्ति निमित्तस्य न ब्रह्म साधारण्यम सर्व कर्म फलप्रदस्य ब्रह्मणः श्रेयसी वा अनिष्ट फलेपि जनकत्वात्। अच्छा, एतावता श्रेयस्तजनकत्वात् इति पर्यन्तम् अविनाभावपक्षः साधितः। जी तज्जननयोग्यत्वपक्षः द्वितीयः। जी द्वितीये पक्षे धर्मशब्द प्रवृत्ति निमित्तस्य च ब्रह्म साधारण्यम्। न ब्रह्म साधारण। निमित्तस्य न ब्रह्म साधारण्यम्। जी सर्वकर्मप्रद फलप्रदस्य ब्रह्मणः श्रेयसी इव अनिष्टफलेपि जनकत्वात्। जी धर्मशब्द प्रवृत्ति निमित्तस्य ब्रह्म साधारण्यं नास्ति। सर्वकर्मफलप्रदस्य ब्रह्मणः श्रेयसी इव अनिष्टफलेपि जनकत्वात्। यथा शेनयागात्।
ननु बलवदनिष्ठ अननुबन्धित्वम् इत्यस्य बलवदनिष्ठजननायोग्यत्वं नार्थः। अनिष्टजनकत्वं सर्वखलु कर्मफलप्रदत्वे सति अपि बलवदनिष्ठजननायोग्यत्वम् अस्य अर्थः नास्ति। दुरितोत्पादन जनन इत्यादि तथा सति नित्यबुद्ध्या स्वर्गोद्देशेन वा अनुष्ठितस्य ज्योतिष्ठोमस्य धर्मत्वाभावापत्तेः। जी स्वर्गोद्देशेन अनुष्ठितस्य ज्योतिष्ठोमस्य बलवद अनिष्टजननायोग्यत्वं योग्यत्वं न भविष्यति। बलवत् तत्र अस्मिन् पक्षे बलवद इष्टजननायोग्यत्वात् धर्मत्वाभावापत्तेः। तथा सति नित्यबुद्ध्या स्वर्गोद्देशेन नित्यबुद्ध्या स्वर्गादीनां ज्योतिष स्वर्गादीनां स्वर्ग नित्यस्वर्ग स्वर्गं स्वर्गे नित्यबुद्धिं निदधतां यदि ज्योतिष्ठोमादीनाम् अनुष्ठानं क्रियते तो तत्र धर्मत्वाभावापत्तेः। एकस्मै वा अन्ये यज्ञकृतवः कामाय आहर्यन्ते सर्वेभ्यो ज्योतिष्ठोम इति श्रुत्या साधनत्वेन अवगतस्य तस्य वैरिविपत्तिं प्रति अपि साधनतया शेनयागादिवत् बलवदनिष्टजनन योग्यत्वात्। तो अनिष्टजनन योग्यत्वं कस्य भवति? वैरिविपत्तिः। अनुष्ठातुस्तु वैरिविपत्तिजन्य प्रीतिरेव तावत् भवति। जी किन्तु श्रेयो अर्थम अनुष्ठिते यस्मिन् बलवदनिष्टजननार्थं तस्य प्रयोगान्तरं नापेक्षन्ते तद् बलवदनिष्ठानुबन्धी इति भिन्नत्ति भिन्नत्वम् अर्थः। बलवदनिष्ठानुबन्धित्वं तद्भिन्नत्वम् अर्थः। बलवदनिष्ठानुबन्धत्वं बलवद अनिष्टजननायोग्यत्वम् अस्य अर्थः भिन्नं भवति। जी तथा च तथा च स्वर्गाद्यर्थम अनुतिष्ठतेपि ज्योतिष्टोमे बलवद अनिष्टजननार्थे योग सिद्ध्यधिकरण न्यायेन वैरी विपत्ति फलोद्देश्यकम प्रयोगांतरम अपेक्षत इति प्रयोगांतरा अनपेक्ष भिन्नत्वात् धर्मः वैरी विपत्त्यर्थम अनु अनुष्ठिते तदर्थे प्रयोगांतरम नापेक्षत इति भावाद तद्भिन्नत्वाभावात् धर्म इति व्यवस्था संगच्छते अधर्म इति व्यवस्था संगच्छते। एवं च अनुष्ठिते ब्रह्मणि अनुष्ठितम् अनुष्ठानानन्तरं नापेक्षत इति विशेषणयोः अन्वयात् तथा भूतं तद्भिन्नत्वम् अस्ति इति प्रवृत्तिनिमित्तस्य ब्रह्मसाधारण्यं लभ्यते। यद् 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 यद्युदात्र अपेक्ष यदि उदगात्र अपच्छेदवतः शेनयागस्य अंगविकलतया वैरी विपत्ति फलपर्यवसाने तत्पर्यवसान रूप फलवदनिष्ठ जननार्थम अपच्छेद प्रायश्चित्त रूप प्रयोगांतरपेक्षत्वेन तदनपेक्ष भिन्नतया धर्मत्व प्रसंगो दोषः स्यात् तस्य शेनयागादि यदा तस्मिन् सांगे अनुष्ठित इति विशेषणीयम्। यदि एवमपि कृत्वा श्रितो योगुणो वैरिविपत्तिफलस्य सांगत्वेपि तदाश्रयङ्गवैकल्ये गुणाच्च न फलं सिद्ध्येत विगुणः कृत्वाश्रयाः अपाश्रयात् इति न्यायतः फलपर्यवसानाभावेन तत्पर्यवसानपूर्वक बलवद जननार्थ प्रयोगान्तरापेक्षया तद अनपेक्ष अभिन्नत्वेन धर्मत्व प्रसंगो दोषः स्यात्। तदा जी तदा
साङ्गम् इत्यस्य फलजननार्थम् अपेक्षितेन सर्वेण सहितत्वम् अर्थो अस्तु। एवमपि शेनजन्यदुरितस्य प्रायश्चित्तादीना क्षपणे सति बलवद अनिष्टजननार्थ अपेक्षा प्रयोगान्तरापेक्षा सत्वात् तस्य धर्मत्व प्रसंगो दोष इति चेन्न। फलान् फलानि फलान्यतज्जन्या पूर्व देखो, शेनयागस्य जी शेनयागेन शेनयागानन्तरं प्रायश्चित्तम् अपि शेनयागाङ्गत्वेनैव शास्त्रेषु निर्दिष्टम्। जी शांतिरण शेनयागदुरितस्य प्रायश्चित्तादिना क्षपणे सति बलवदनिष्टजननार्थं प्रयोगान्तरापेक्षा सत्वात् तस्य धर्मत्वप्रसंगो दोष इति चेत् न फलानि अतजन्य अपूर्वनाशकाभावे सति इत्यपि विशेषणोपादानात्। एवं च फलजननापेक्षित सर्वसहिते यस्मिन्ननुष्ठिते फलानि अतज्जन्या पूर्वनाशकाभावे च सति बलवद अनिष्टजननार्थं प्रयोगान्तरं नापेक्षते तद्वद बलवद अनिष्टानुबन्धी न तु फलजननापेक्षित सर्वसहिते यस्मिन् अनुष्ठिते फलानि अतज्जन्यपूर्वनाशकाभावे च अपूर्वनाशकाभावे च सत्यपि बलवदनिष्टजननार्थं प्रयोगान्तरम् अपेक्षते तद्भिन्नं बलवद अनिष्टानुबन्धी। जी तत्र बलवदनिष्टानुबन्धित्वं तत्र आशङ्क्यते। येन ब्रह्मापि बलवदनिष्टानुबन्धी इति प्रवृत्तिनिमित्तस्य तत्साधारण्यं न स्यात्। यद्वा बलवदनिष्ठा अननुबन्धित्वं श्रेयो विशेषणं न तु साधनस्य। श्रेयसः विशेषणं बलवद अनिष्ट अननुबन्धित्वं श्रेयसो विशेषणं न तु साधनस्य तच्च फलदेशो अनुष्ठाने बलवदनिष्टप्रयोजको न भवति। साधनं फलोद्देशोऽनुष्ठाने बलवदनिष्टप्रयोजको न भवति। तत्त्वं तथा भूतश्रेयो अलौकिकसाधनत्वम्। ब्रह्मसाधारणमिदं धर्मशब्दस्य सिद्धसाध्यसाधारण्यं कर्ममीमांसकानामपि सम्मतम् एव। धर्मशब्दस्य ब्रह्मसाधारणं सिद्धसाध्यसाधारण्यं कर्ममीमांसकानामपि सम्मतम् एव। यदाहु द्रव्यक्रियागुणादीनां धर्मत्वं स्थापयिष्यते तेषाम् ऐन्द्रियकत्वेपि न तादरूपेण धर्मता। द्रव्यक्रियागुण इत्यादीनां धर्मत्वं स्थापयिष्यते तेषाम् ऐन्द्रियकत्वेपि तादरूपेण धर्मता न भवति। तस्मात् ब्रह्मसाधारणो धर्मशब्दः इति चेत् मैवम् अथातो धर्मजिज्ञासा धर्मविचारप्रतिज्ञानन्तरं को धर्म इति विचार्य परधर्मशब्दार्थजिज्ञासायां प्रवृत्ते चोदनालक्षणोऽर्थो धर्म इति सूत्रे यः च्युतप्रेरणा इति धातुनिष्पन्नचोदना शब्दोक्त प्रवर्तकवाक्ये वाक्यप्रमेयोऽर्थः स धर्मः इति तदर्थकथनेन यस्य श्रेयस्साधनं विध्यैकगम्य तस्यैव धर्मशब्दार्थात्वावगमात्। धर्मशब्दार्थत्वावगमात् न च शब्द तदुपजीवी प्रमाणेतर प्रमाणजन्य प्रमिति विषय कार्यकत्वारूप अलौकिकत्वापेक्षया प्रवर्तकत्वरूप शब्दविशेषणाधिकस्य विध्यैकगम्यत्वस्य गुरुत्वालौकिकत्वमेव लघुधर्मशब्दप्रवृत्तिनिमित्ते निवेशनम् इति वाच्ये। जी अस्य विचारश्व भविष्यति। जी न च शब्द तदुपजीवी प्रमाण इतर प्रमाणजन्य प्रमिति अविषय कार्यकत्व
रूपालौकिकत्वापेक्षया प्रवर्तकत्वरूपशब्दविशेषणाधिकस्य विध्यैकगम्यत्वस्य गुरुत्वादि गुरुत्वादिव गुरुत्वादि लौकिकत्वमेव लघुधर्म शब्द प्रवृत्ति निमित्ते निवेशनीयम् इति वाच्यम्। इति वाच्यम्। वेद्यव्यवहारेण च शब्दार्थो निश्चयो न तमनादृत्य लाघवम् अनुसर्तुं युक्तम्। जी स्वामी। तत्र धर्मशब्दस्य ब्रह्मशब्दस्य धर्म इत्यस्मिन्नेव रूढिः इति पक्षः उपस्थाप्य तस्य निराकरणं क्रियते। जी स्वामी। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सत्कं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावभासिने च नारायण पादाभ्याम्।ความรีเกลียดตัวแล้วก็เกณฑ์สิ่งแบบดับเบิลเลยเรื่องที่เราไม่ได้ทำมัน